गणेशपुराणं क्रीडाखण्ड 51तमोऽध्यायः। काशीराज्यस्य विमान आरोहणम्। व्यास उवाच कथमाराधितस्तेन काशीराजेन विघ्नराट् कथं च चर्मदेहेन गतस्थानमनुत्तमम् एतन्मे शंस भगवन् शृण्वन् स्तृप्यामि न क्वचित्। कवच सम्यक् शृणु महाबुद्धे कथां पापप्रणाशिनीं कथयामि महाबुद्धे इतिहासं पुरातनं यथा निर्वासनो भूपः स्वानन्दभवनं गतः महिमानं परिज्ञाय मुद्गलाज्ञानसागरात् कायेन मनसा वाचा गणेशे भक्तिमानभूत्। गोदानानि महाभक्त्या गजादानान्यनेकशः रताश्वगृहधान्यानि दशदानान्यजानपि विनायकप्रीतये स ददात्येव दिने दिने मिष्टान्नभोजनैर्विप्रान् स्तोषयित्वा धनादिभिः। गणेशदृढभक्तिं स याचते स्म दिने दिने माघशुक्लचतुर्थ्यां स भौमवारे शुभे दिने। स्नानं चक्रे उषःकाले सन्ध्यां नित्यविधिं तथा भूषयित्वा तथात्मानं नानालङ्कराणां शुकैः आकायं सकलान् लोकान् ब्राह्मणान् सुहृदोपरान् पूजयामास विविधैरत्नरं शुकसञ्चयैः। वारं वारं पश्यति स्म विमानागमनं नृपः सभातो गन्तुकामांस्तान् निषेधति मुहुर्मुहुः। ततो विनायको ज्ञात्वा कालं तस्य महात्मनः प्रेषयामास दूताभ्यां विमानं द्युतिमत्तरम्। गणेश उवाच प्रमोदामोदगत्वा तु काशीराजं धरातले मद्भक्तमत्राणयते विमानवरमास्थितम्। कवच तदाज्ञां प्राप्य तं नत्वा दिवो लोकादुभौ तदा दिव्यं विमानमादाय काशीराजं समीयतुः। तत्तेजो दर्शितालोका मेनिरे प्रलयानलं केचिच्च मेनिरे व्यभ्रे विद्युत्पातमिवागतम्। तर्कयामासुरपरे पतन्तं रविमण्डलं घण्टानां चैव तूर्याणां गन्धर्वाप्सरसां स्वनं श्रुत्वान्ये जज्ञिरेयाणं गणेशकृपया गतम्। अङ्गणे काशीराजस्य समुत्तीर्णं श्रियालसत्। आगतो राजनिकटे प्रमोदामोदसंज्ञका गणौ दिव्याम्बरधरो दिव्यभूषा विराजितो दिव्यमाल्याणुलेपाद्यैर्दिव्यदीप्त्या स्मराविव विनायकस्वरूपौ तौ न
स्थित्वा राजा निजासने उपविश्य प्रपूज्याशो यावत् पृच्छति तौ नृपः तावत्तावो चतुर्दूतौ सर्वलोकेत शृणु राजन् प्रवक्ष्यामि वाक्यं वैनायकं शुभम् न भक्तस्त्रिषु लोकेषु त्वत्प्रीतिकरो नृपः त्वां ध्यायन्ति दिवारात्रं त्वद्गुणान् वदते निशम् धन्योऽसि जन्मसाफल्यं कृतं पुण्यवता त्वया त्वद्दर्शनात् क्षिप्रतरं नष्टं पापं तमोमत् न जानीव स्तपः किं ते न जानीव स्तपः किं ते कृतं जन्मान्तरेषु च परब्रह्मस्वरूपोऽयं बालरूपी विनायकः भवतां गृहमागत्य नानालीला अदर्शयत् देवस्य देवभक्तस्य महिमा नैव गोचरः यतो विनायको देवस्त्वां चिन्तयति सर्वदा त्वदर्थं प्रेषितं यानं दिव्यं वैभवसंयुतं न यावो दिव्यलोकं त्वां तदज्ञावशवर्तिना शीघ्रमानयतां काशीराजमित्याह नौ विभुः शृण्वत्सु सर्वलोकेषु शुश्रावस वचस्तयोः अमृताब्धौ निमग्नो भूतानन्दाश्रुसृजन्मुहुः देहावस्थां पुनर्लब्ध्वा प्रणम्येतौ उवाच सः धन्यं जन्म च पितरो निष्ठभक्तिश्च सम्पदा यद्दुर्लभो मया दृष्टो चरणौ वां शुभवः विनायकस्वरूपेण प्राप्तो नेतं परं स्थलम् इक्षुसागरमध्यस्थं दुर्दर्शं चर्मचक्षुषा यन्निर्गुणं चिदानन्दं परं ब्रह्म सनातनम् विश्वोत्पत्तिस्थितिलय हेतुभूतमगोचरम् यदनुभ्योऽप्यणुतरं स्थूलास्थूलतरं च यत् सर्वत्र गमसक्तं च साकारं गुणभोक्तृ च नानारूपम् अरूपं च भूभारहरणोद्यतम् तेन मे रङ्कभूतस्य कृपेयं महती कृता इत्युक्त्वा स नमस्कृत्य सर्वाणालिङ्ग्य प्रेक्ष्य च दूताऊचे त्वारुहतं प्रणिपात पुरःसरम् पश्चादहं समारोक्ष्ये विमानं मर्त्य दुर्लभम् अमात्याभ्यां नमस्कृत्य पुत्रं दत्त्वा तयोकरे प्रजानां पालनं कार्यं धर्मेण च बलेन च मुद्गलेन च तत्प्रोक्तम् अनुभूतमिदं मया इत्युक्त्वा चर्मदेहेन रुरोहयाणमुत्तमम् अधिष्ठितं तु दूताभ्यां पूजिताभ्यामनेकधा आरूढस्य च तत्रस्य देहो भूद्रवीसन्निभः
दिव्यैर्गन्धैरलङ्कारै स्थाभ्यां सम्पूजितोंशुकैः गतौ तौ वायुवेगेन दर्शयन्तौ च तौ नृपम् भूतप्रेतपिशाचानां लोकं दुष्कृतकर्मणा यत्र ते विकृताकारा ऊर्ध्वपादा अधोमुखाः पृष्ठभागमुखा केचिन्मस्तकाक्षास्तथा परे हृदि नेत्रा पृष्ठनेत्राः सूक्ष्मकण्ठा महोदराः यथा रश्मो जालगते भ्रमन्ति परमाणवः तथा भ्रमन्ति गगनेनेकरूपासु दुःखिनः कोऽयं लोको दूतवरो ब्रूतम् इति सोऽब्रवीत् कोऽयं लोको दूतवरो ब्रूतम् इति सोऽब्रवीत् इति श्रीगणेशपुराणे क्रीडाखण्डे 150तमोऽध्यायः।